Namaskaram. For the occasion of Mahashivaratri 2023, we at the Ganapati are organizing a special Sri Rudra Ganaparayana by qualified Vedic scholars along with Archana and Abhisheka to Lord Shiva. If you wish to register your name for the Sankalpa and to support our efforts, please use the links in the description below or visit ganapati.com. Thank you. Namaskaram. नमो दुन्दुभ्याय दुन्दुभ्याय च चाहनन्याय आहनन्याय च आहनन्यायेत्याहनन्याय च नमः नमो धृष्णवे धृष्णवे च च प्रमृषाय प्रमृषाय च प्रमृषायेति प्रमृषाय च नमः नमो दूताय दूताय च च प्रहिताय प्रहिताय च प्रहितायेति प्रहिताय च नमः नमो निषङ्गिणे निषङ्गिणे च निषङ्गिण इति निसङ्गिणे चेषु धिमते इषु धिमते च इषु धिमत इति शुधिमते च नमः नमस्तीक्ष्णेशवे तीक्ष्णेशवे च तीक्ष्णेशव इति तीक्ष्ण इषवे चायुधिने आयुधिने च नमः नमस्वायुधाय स्वायुधाय च स्वायुधायेति सु आयुधाय च सुधन्वने सुधन्वने च सुधन्वन इति सुधन्वने च नमः नमः श्रुत्याय श्रुत्याय च च पथ्याय पथ्याय च नमः नमः काट्याय काट्याय च नीप्याय नीप्याय च नमः नमः सूद्याय सूद्याय च सरस्याय सरस्याय च नमः नमो नाद्याय नाद्याय च वैषन्ताय वैषन्ताय च नमः नमः कूप्याय कूप्याय चावट्याय अवट्याय च नमः नमो वर्ष्याय वर्ष्याय चावर्ष्याय अवर्ष्याय च नमः नमो मेघ्याय मेघ्याय च विद्युत्याय विद्युत्याय च विद्युत्यायेति विद्युत्याय च नमः नमः ईध्रियाय ईध्रियाय च चातप्याय आतप्याय च आतप्यायेत्या तप्याय च नमः नमो वात्याय वात्याय च रेश्मियाय रेश्मियाय च नमः नमो वास्तव्याय वास्तव्याय च वास्तुपाय वास्तुपाय च वास्तुपायेति वास्तुपाय चेति च ॐ